ഓം നമോ ഭഗവതേ വാസുദേവായ പുരുഷസൂക്തം ജപത്തിനും പൂജയിൽ അഭിഷേക മന്ത്രമായും ഹോമത്തിനും ഒക്കെ ഉപയോഗിക്കുന്ന വിശിഷ്ട സൂക്തമാണിത് തൈത്രിയാരണ്യകത്തിലെ തൃതീയ പ്രശ്നമായാണ് ഇത് പൂർണ്ണരൂപത്തിലുള്ളതെങ്കിലും എല്ലാ വേദങ്ങളിലും ഈ സൂക്തത്തിൻ്റെ ഭാഗങ്ങൾ ദൃശ്യമാണ് സൃഷ്ടിസ്ഥിതികളുടെ ഗൂഢമായ പ്രവർത്തനക്രമം ഇതിൽ ഒളിഞ്ഞിരിക്കുന്നു ഇതിൻ്റെ ജപം വഴി സൃഷ്ടാന്ത്മകമായ ഓജസ്സും തേജസ്സും വർദ്ധിക്കാനിടയാവുന്നു സന്താനലാഭത്തിനു വേണ്ടിയും ഇത് ജപിക്ക് ജപിച്ച് നെയ്യ് നൽകാറുണ്ട് ഇതിൻ്റെ ഋഷി നാരായണനും അനുഷ്ടുപ്പ് തൃഷ്ടുപ്പ് ഛന്ദസ്സും പരമപുരുഷൻ ദേവതയുമാണ് പുരുഷസൂപ്തം ॐ तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवीस्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगादु भेषजं शं नोऽस्त्युद्युपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्रपात् स भूमिं विश्वतो मृत्वा अत्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येशानः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायागुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि उदैत् पुरुषः पादो स्वेहाभवात् पुनः तदो विश्वं विक्रामद् शासनानशने अभि तस्माद्विराडजायता विराजोऽधिपूरुषः स जातो अत्यरिच्यदा पश्चात् भूमिमधोपुर यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यम् ग्रीष्म इध्मः शरद्दविः सप्तास्यासन् परिधयः त्रिसप्तसमिथकृदाः देवा यद्यज्ञं अबध्नन् पुरुषं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयजन्दा साध्यार्षयश्चये तस्मात् यज्ञात् सर्वहुदः सम्भृतं पृषदाज्यं पशुगुंस्तागुंश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्चये तस्मात् यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद् यजुस्तस्मादजायदा तस्मादश्वा अजायन्दा, एके चोभयादः तस्माद तस्माद्जाता अजा वयः यत्पुरुषं व्यदधुः कथिताव्यकल्पयन् मुखं किमस्य कौ बाहु का ऊरुपादा उच्येदे ब्राह्मणोऽस्य मुखमासीत बाहूराजन्यः कृतः ऊरुतदस्य यद्वैश्यः पद्भ्यागुं शूद्रोऽजायदा चन्द्रमा मनसो जातः सूर्यो अजायदा मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायदा नाभ्या आसीदन्तरिक्षं शिष्णौदौ समवर्तदा पद्भ्यां भूमिर्दिश तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्दम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धादा पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वान् अमृत इह भवति नान्यपन्ध अयनाय विद्यते यज्ञेन यज्ञमयजन्ददेवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः स चन्दे यत्र पूर्वे साध्या सन्ति देवाः अद्भ्यः सम्भुतः पृथिव्यैरसा च समवर्तदाधी तस्य तुष्टा विदध्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदं पुरुषं महान्दम् आदित्यवर्णं तमसस्परस्तात् तमेवं विद्वानमद इह भवति नान्यः पन्दा विद्यधेयनाया प्रजापतिश्चरति गर्भे अन्धः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेप्य आतपदि यो, देवे यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुजाय ब्राह्मये रुचं ब्राह्मं जनयन्दहा देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्याद् तस्य देवा असन्वशे क्रिंश्च ते लक्ष्मीश्च पत्न्यौ अहो रात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणा अमं मनीषाणा सर्वं मनिषाणा ॐ तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवीस्वस्तिरस्तु नः स्वस्तिर्मानुक्षेभ्यः ऊर्ध्वं जिगादुफेशजं शं नोऽस्त्युद्युपदे शं चतुष्पदे ॐ शान्ति शान्ति shanti